ओम नमः पाणिनिकात्यायन पतंजलिभ्यो शब्दविद्या संप्रदायकर्तृभ्यो नमो महद्भ्यो गुरुभ्यो वंशर्षिभ्यो नमो नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तत्र यः अस्माभिः सूत्रमारब्धमासीत् येन विधिस्तदन्तस्य एवं किल? नाम यच्छब्दस्वरूपमुपादाय यो विधिरारभ्यते सः तस्य तदन्तस्य च भवति इति तदन्तस्य विधानार्थम् अस्माभिः सूत्रमारब्धं येन विधिस्तदन्तस्य तस्य विवेचनं क्रियमाणम् आसीत्। तत्र किमुक्तं विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति। अस्मिन् सूत्रे स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यस्मात् सूत्रात् स्वमिति अनुवर्तते तस्य षष्ट्यन्ततया विपरिणामः भवति इति हेतोः स्वस्य च रूपस्य इति तत्र सम्पद्यते। परन्तु विशेषणम् इति कथं लब्धम् इत्युक्ते येन इति यद्वर्तते तर्हि अत्र यः यच्छब्दस्य नाम या तृतीया वर्तते सा करणे तृतीया। यच्छब्देन यच्छब्दस्वरूपम् उपादाय यो विधिरारभ्यते इत्युच्यते। एवं तर्हि तेन विधिना नाम येन नाम यच्छब्दस्वरूपमादाय यो विधिरारभ्यते तेन विधिना स्वस्य ग्रहणं तु भवत्येव। स्वं रूपं शब्दस्य शब्दसंज्ञा इति संज्ञेति। ततः तदन्तस्यापि ग्रहणं भवति इत्यस्ति। तेन शब्दस्वरूपेण नाम यो विधिरारभ्यते तर्हि तच्छब्दस्वरूपेण विधिना इत्युक्ते नाम तच्छब्दस्वरूपेण स्वस्य तदन्तस्य च ग्रहणं भवति इति। तर्हि वृत्तिः कथं लेखनीया आसीत्? यच्छब्दस्वरूपम् उपादाय यो विधिरारभ्यते तेन शब्दस्वरूपेण स्वस्य तदन्तस्य च सः अन्ते यस्य इति तदन्तः इति किल, तस्य च ग्रहणं लेखनीयमासीत्। परन्तु तत्र कथं लिखितं? विशेषणं तदन्तस्य संज्ञा स्यात् इति। विशेषणं तदन्तस्य संज्ञा स्यात् इति विशेषणपदं कथम् आगतम् इति। करणे तृतीया इत्युच्यते किल। करणं नाम व्यापारवत् इति। यतोहि व्यापारवत् यच्छब्दस्वरूपम् उपादानं नाम ग्रहणं। यच्छब्दस्वरूपं गृहीत्वा यः विधिः आरभ्यते इति उपादाय इत्यस्य गृहीत्वा इत्यर्थः। एवञ्च अत्र किमागतं? विशेषणं तदन्तस्य संज्ञा स्यात् इत्यत्र येन इत्यनेन विशेषण इति शब्दोऽपि तत्र आनेयः अस्माभिः। तत्र येन इति करणे तृतीया वर्तते, ततः विशेषणमिति लभ्यते। इति चेत् तत्र करणं भवति व्यापारवत् इति। व्यापारवत्वे सति असाधारणकारणत्वम् अथवा व्यापारवद् असाधारणं कारणं करणं, व्यापारवत्वे सति असाधारणकारणत्वं करणत्वम् इति तत्र परिष्कारः कश्चन वर्तते लघुबुधः। तत्र अस्माभिः एकम् उदाहरणं प्रदर्शितं। रामेण बाणेन हतो बाली इत्यत्र बालिनः तत्र हननं यदा क्रियते बाणेन तर्हि तत्र बाणस्तावत् कर्तृअधीनः रामस्य अधीनः भवति। एवम् अनन्तरं तच्च हननक्रियायां नाम कीदृशः तत्र वर्तते? हननक्रियायां प्राणवियोगानुकूलव्यापारः, प्राणहरणानुकूलव्यापारः बाणेन क्रियते। परन्तु तत् प्राणहननानुकूलव्यापारः इति नाम असाधारणं कारणं तस्य मरणं प्रति इदमेव। तर्हि प्राणहरणानुकूलरूपं यत् असाधारणं कारणं वर्तते तत्प्रति बाणस्य नाम कारणत्वम् अस्ति। एवम् असाधारणं कारणमपि इदमेव भवति बाणः यद्वर्तते। तर्हि प्राणहननानुकूलरूपं नाम यत् फलं लभ्यते क्रियायाः यत् फलम् इति तथा ग्राह्यम्। एवञ्च तत्प्रति असाधारणं कारणमस्ति, ततः प्राक् कश्चन व्यापारोऽपि भवति बाणस्य। कः व्यापारः? शरीरस्य द्वेदिभवनानुकूलव्यापारः अथवा चर्मच्छेदनानुकूलव्यापारः, शरीरभेदनानुकूलव्यापारः यथा कथञ्चित् गृह्यताम्। तर्हि शरीरं भित्त्वा चित्वा वा अन्तः यदा बाणः प्रविशति तर्हि तादृशव्यापारात् परमेव तादृशव्यापारवानयं बाणः प्राणवियोगानुकूल नाम हननानुकूलव्यापारं प्रति असाधारणं कारणं भवति। एवं यत् फलं तदेव किल।
प्राणवियोगः भवति तदेव फलं। तर्हि प्राणवियोगं प्रति असाधारणं कारणमपि इदं भवति। तर्हि तद् विशेषणं नाम तत्र करणमिति आगतं। तर्हि करणे तृतीया इति कृत्वा यथा तत्र करणेन अस्माभिः किम् उच्यते, व्यापारवत्वम् उच्यते। तर्हि तादृशव्यापारः विशेषणस्यापि कश्चन भवति इति। विशेषणस्य कः व्यापारः? व्यावृत्तिः व्यापारः, इतरव्यावृत्तिः व्यापारः इति उच्यते। तर्हि इतरव्यावृत्तिः व्यापारः इति कृत्वा यथा तत्र मङ्गलश्लोके यः अपि मया उक्तं, परौ भू अवज्ञाने इति अवज्ञाने इति विशेषणदानेन धातुनामनेकार्थत्वात् इत्यादिरीत्या अस्माभिः अर्थः कल्पितः। अत एव तत्र परिभाव्य इत्यस्य सम्यगालोच्य इत्यपि अर्थः अस्माभिः स्वीकृतः। अन्यथा परिभव परिभाव तत्र तिरस्कारार्थे वर्तते इति कोशे। तर्हि इदानीमत्र प्रकृते इतरव्यावृत्ति रूपव्यापारः यः वर्तते तत् साजात्येन तत् समानतया अत्र स्वीकृत्य विशेषणमिति शब्दः उपात्तः इति। नाम यत् शब्दस्वरूपम् उपादाय यः विधिः आरभ्यते सः तस्य तदन्तस्य भवति। तर्हि शब्दस्वरूपं विशेष्यं यदासीत् तदत्र विशेषणदेव। नाम विशेषणं तदन्त, तत्र यदि किञ्चित् विशेषणं दीयते तर्हि नाम प्रातिपदिकात् इति सामान्यतया विशेषः। तर्हि प्रातिपदिकात् प्रत्ययः भवति। कीदृशप्रातिपदिकात्? अदन्तात् प्रातिपदिकात् इति विशेषणं तत्र भवति। एवं किल? तद्रीत्या प्रकृतेऽपि किमस्ति, धातोः इत्यधिकृत्य एरच् इति विधिः आरब्धः इति सूत्रं वर्तते। किं करोति? ईकारान्तं नाम इ इति वर्तते, तदन्तस्य इति तु अस्मिन् सूत्रे उच्यते। एवञ्च धातोः इत्यधिकृत्य ई वर्णः यः वर्तते, ईस्वरूपकः यः धातुः नाम धातु इत्यधिकारे वर्तते, अच् प्रत्ययः विधीयते। किं सर्वेभ्यः धातुभ्यः भवति वा इत्युक्ते नैव। धातु इत्यस्मिन् अधिकारे अच् प्रत्ययः भवति, स च अच् प्रत्ययः इकाररूपधातोः भवति। एतत् सूत्रबलात् तदन्तस्यापि नाम इकारान्तात् धातोरपि भवति इति। तर्हि इतरव्यावृत्तिः उच्यते खलु, व्यापारः कश्चन व्यापारः भवेत्। इतरव्यावृत्तिः व्यापारः नाम इकाररूपधातोः अनन्तरम् इकारान्तात् धातोः प्रत्ययः भवति इत्युक्ते अन्येषां धातूनां तत्र व्यावृत्तिः जाता। नाम स उकारान्तो अकारान्तो एतादृशम् अस्ति चेत् तस्य व्यावृत्तिः कृता। तर्हि व्यापारवत् असाधारणं कारणम् इत्यपि उक्तमासीत् अस्माभिः। दलद्वयं निक्षिप्तं किल तत्र। तर्हि दलद्वयनिक्षेपे व्यापारवत्तु नाम इतरव्यावृत्तिरूपव्यापारस्तु अस्ति। असाधारणं कारणं किं प्रति इत्युक्ते इदानीं यः अच् प्रत्ययः भवति तर्हि अच् प्रत्ययविधिं प्रति असाधारणं कारणमपि भवति इकारः धातोः इत्यधिकारे। नाम इकाररूपधातोः अथवा इकारान्तात् धातोरेव अच् प्रत्ययः भवति इति अच् प्रत्ययविधानरूप असाधारणं कारणं तत्र इकार एव तादृशविधिं प्रति इति कृत्वा समन्वयः भवति। तर्हि किं जातं तेन? इतरव्यावृत्तिः नाम अन्येषां धातूनां व्यावृत्तिः, अचः नाम अच् प्रत्ययस्य उत्पत्तिश्च तत् प्रति असाधारणं कारणम् इकारः इति समन्वयः जातः। अतः येन इति या करणे तृतीया वर्तते तत्र व्यापारवत्वं तथा यथा नाम तत्र करणम् इत्युच्यते किल, करणं नाम व्यापारवत्। तर्हि व्यापारवत् करणं भवति, तद्रीत्या विशेषणस्यापि कश्चन व्यापारः भवति। अतः तत्र येन इति या तृतीया वर्तते तद्बलात् विशेषणम् इति अत्र स्वीकृतम्। तर्हि यत् शब्दस्वरूपम् उपादाय यो विधिरारभ्यते तेन शब्दस्वरूपेण किं भवति? स्वस्य तदन्तस्य च ग्रहणं भवति। येन इत्युक्ते येन शब्दस्वरूपेण इत्यर्थः। यत् शब्दस्वरूपम् उपादाय यो विधिरारभ्यते तेन शब्दस्वरूपेण स्वस्य ग्रहणमपि भवति, तदन्तस्यापि भवति, सः अन्ते यस्य इति कृत्वा इकाररूपधातोरपि ग्रहणं भवति, इकारान्तात् धातोरपि इत्यपि ग्रहणं भवति। तेन अच् प्रत्ययः सिद्ध्यति इत्येतावत्पर्यन्तं तथा प्रतिपादितं। यः इदानीं तत्र यदि एवं रीत्या उच्यते तर्हि अस्य सूत्रस्य अतिप्रसक्तिः स्यात्, अतिव्याप्तिः। नाम यत्र अनपेक्षितं तत्रापि अस्य प्रवृत्तिः स्यात्। तर्हि यत्र कुत्रापि शास्त्रे
यत्किंचित् शब्दस्वरूपम् उपादाय कश्चन विधिः आरब्धः इत्युक्ते सः विधिः तेन शब्दस्वरूपेण गृह्यमाणः विधिः तस्य तु भवत्येव तदन्तस्यापि भवति इत्युक्ते सर्वत्रापि प्रसज्येत इति कृत्वा अतिव्याप्तिः भवति इति नियमस्य संकोचः क्रियते सर्वत्रापि अस्य प्रवृत्तिः न स्यात् अन्यथा क्लेशः इति कुत्र इत्युक्ते इदानीं तत्र अत एव तत्र किं समासप्रत्ययविधौ किं सर्वत्रापि तत्र एवं नास्ति बहुत्र प्रवर्तते इत्युक्ते न समासविधौ प्रत्ययविधौ च प्रतिषेधः वक्तव्यः इति अस्ति वार्तिकं तदर्थं समासविधौ प्रत्ययविधौ प्रतिषेधः वक्तव्यः तत्र समासश्च प्रत्ययश्च समासप्रत्ययौ तयोः विधिः समासप्रत्ययविधिः तस्मिन् कर्तव्ये नाम समासप्रत्यय तस्मिन् नाम समासप्रत्ययविधौ कर्तव्ये नाम समासविधौ प्रत्ययविधौ च कर्तव्ये तदन्तग्रहणं न कर्तव्यं समासप्रत्ययविधौ तदन्तग्रहणस्य प्रतिषेधः वक्तव्यः इति कथं नाम इदानीं कृष्णं श्रितः कृष्णश्रितः इति द्वितीया तत्पुरुषसमासः उच्यते द्वितीया श्रितातीत पतित गतात्यस्त प्राप्तापन्नैः इति एकं सूत्रमस्ति समासप्रकरणे तत्पुरुषसमासप्रकरणे प्रारम्भे एव भवति द्वितीया तत्पुरुषसन्दर्भे तर्हि द्वितीयान्तं समस्यते श्रितादि सुबन्तप्रकृतिकप्रातिपदिकैः श्रितादि सुबन्तप्रकृतिकप्रातिपदिकैः द्वितीयान्तं समस्यते इत्युक्तं तर्हि कृष्णं श्रितः इति श्रित इति सुबन्तप्रकृतिकं यत् प्रातिपदिकं श्रित तेन साकं कृष्ण इत्यस्य नाम द्वितीयान्तं यदस्ति कृष्णम् इति तस्य समासः भवति तर्हि द्वितीयान्तम् इत्युक्ते कृष्णं श्रितः कृष्णश्रितः इति यथा समासः उच्यते तर्हि द्वितीयान्तेन इदानीं कृष्ण इति गृहीतं किल तर्हि द्वितीयान्तं नाम यत्र प्रत्ययग्रहणं क्रियते तत्र तदन्तस्य ग्रहणं तु भवत्येव अतः द्वितीया इति कथनेन द्वितीयान्तं समस्यते इति अस्माभिः उच्यते परन्तु द्वितीयान्तम् अन्ते यस्य इति द्वितीयान्तान्तं तस्यापि ग्रहणं स्यात् द्वितीयान्तस्य तु अत्र लब्धिः वर्तते एव तर्हि द्वितीयान्तस्य अत्र लब्धिः वर्तते इत्युक्ते द्वितीयान्तान्तं यदस्ति तस्यापि येन विधिस्तदन्तस्य इति सूत्रेण अतिप्रसक्तिः स्यात् इति तद्वारणीयं तेन किं भवति परमकृष्णश्रितः परमकृष्णं श्रितः तत्र परमकृष्णं श्रितः अत्र समासः न भविष्यति नाम कृष्णं श्रितः कृष्णश्रितः इति यद् भवति तद्वत् परमकृष्णश्रितः इति समासः तत्र न विधीयते तत्र परमकृष्णं श्रितः इत्येव भवति परमश्च असौ कृष्णश्च इदानीं द्वितीयान्तेन अस्माभिः कृष्णम् इति गृहीतं तद्वत् द्वितीयान्तं तु कृष्णमिति द्वितीयान्तान्तं नाम परमकृष्ण इति परमश्च असौ कृष्णश्च सः अन्ते यस्य इति तदन्तः इति खलु उक्तं तर्हि सः नाम कृष्णशब्दः द्वितीयान्तं कृष्णम् इति शब्दः अन्ते यस्य नाम परम इति तदन्तस्य नाम शब्दस्वरूपस्य नाम परमकृष्णम् इत्यस्य ग्रहणं स्यात् तर्हि द्वितीयान्तस्य विधीयमानः नाम श्रितादिप्रकृतिकसुबन्तैः सह द्वितीयान्तस्य विधीयमानः समासः कस्य भवेत् द्वितीयान्तान्तस्यापि भवेत् इति अतिप्रसक्तिः भवति तद्वारणाय समासविधौ तदन्तविधेः प्रतिषेधः वक्तव्यः इत्युक्तम् अनन्तरं समासविधौ इदमागतम् अनन्तरं प्रत्ययविधौ इति इदानीं प्रत्ययविधौ अपि प्रतिषेधः वक्तव्यः कस्य तदन्तग्रहणस्य नाम तदन्तस्य तत्कार्यं न भवति इति कथम् इदानीं पश्यन्तु नडस्य अपत्यं नाडायनः इति नडादिभ्यो फक् इति भवति तर्हि नडादिभ्यो फक् इति नड् इति शब्दम् उपादाय यः विधिः आरब्धः नाम फक् इति प्रत्ययः आरब्धः सः फक् प्रत्ययः यथा नड इत्यस्मात् भवति नड इति प्रातिपदिकः तर्हि नडान्तादपि भवेत् येन विधिस्तदन्तस्य नड् इति अन्ते यस्य तत् शब्दस्वरूपं सूत्रनड इति तर्हि सूत्रनडस्य गोत्रापत्यं
यथा नडस्य अपत्यं गोत्रापत्यम् इति नडादिभ्यः फक् इति नाडायनः इति भवति, तद्वत् सूत्रनडस्य अपत्यम् इत्यत्र फक् प्रत्ययः न भवति। कुतः? प्रत्ययविधौ तदन्तस्य प्रतिषेधः वक्तव्यः इति कृत्वा तत्र किं भवति? सूत्रनडस्य अपत्यं सौत्रनाडिः इति भवति। एवं तदिदानीं प्रदर्शयामि भवतां कृते स्क्रीन् द्वारा पश्यन्तु। समासविधौ तत्र एरच् इति आरब्धमासीत्, तत्तु भवद्भिः अवगतमेव, व्यापारपदसाधारणं कारणं करणम् इति। इदानीं पश्यन्तु, तत्र प्रथमं वार्तिकमस्ति। नाम सूत्रेण तत्र अतिप्रसक्तिः आसीत्। एवं सूत्रेण तत्र अतिप्रसक्तिः आसीत् समासविधौ प्रत्ययविधौ च। अतः तद् दृष्ट्वा वार्तिककारेण वार्तिकम् आरब्धम्। एवं दृश्यमानमस्ति किल स्क्रीन्? स्क्रीन् दृश्यते सर्वेषां? दृश्यते। एवञ्च अत्र पश्यन्तु, समास प्रत्ययविधौ प्रतिषेध। समासश्च प्रत्ययश्च समास प्रत्ययौ तयोः विधिः समास प्रत्ययविधिः तस्मिन् समास प्रत्ययविधौ तदन्तविधेः निषेधः कर्तव्यः इति अस्य वार्तिकस्य अर्थः। तत्र समासविधौ आदौ वक्तव्यम्, अनन्तरं प्रत्ययविधौ इति द्वितीयं। तर्हि समासविधौ कथम् इत्युक्ते सूत्रमस्ति द्वितीयाश्रितातीतपतितगताप्यस्तप्राप्तापन्नैः। नाम श्रितादिप्रकृतिकसुबन्तैः, श्रितादिप्रकृतिकं यत् सुबन्तं तादृशैः साकं तैः साकं द्वितीयान्तं यदस्ति तत् समस्यते। एवं तर्हि कृष्णं श्रितः कृष्णश्रितः इति वर्तते। अत्र यथा समासः भवति कृष्णश्रितः, तद्वत् परमश्च असौ कृष्णश्च परमकृष्णः इति। तं परमकृष्णं श्रितः, अत्र समासः नास्ति, अत्र समासः न भवति। कुतः? सः अन्ते यस्य इति। कथं नाम कृष्णशब्दः नाम द्वितीयान्तं कृष्णम् इति शब्दः अन्ते परम इत्यस्य अन्ते तदन्त इत्यनेन इदानीं स्वरूपं गृह्यते परमकृष्णं। तर्हि तस्यापि यदि विधिः भवेत्, येन विधिस्तदन्तस्य इति, तर्हि तस्यापि यदि सः विधिः प्रवर्तते चेत् अत्र अतिप्रसक्तिः आसीत्। तद्वारितं परमकृष्णं श्रितः इत्यत्र समासः न भविष्यति, समासप्रत्ययविधौ प्रतिषेध इति वार्तिकात्। द्वितीयं भवति प्रत्ययविधिः इति। प्रत्ययविधौ किमस्ति? सूत्रनडस्य गोत्रापत्यं सौत्रनाडिः इति। अतः इति सूत्रेण अत्र इयप्रत्ययः भवति, अनन्तरम् अनुशतिकादीनां च इति उभयपदवृद्धिः भवति इति कारणात् सौत्र अत्रापि वृद्धिः, नाडि इत्यत्रापि नकारात् तत्र आकारः दृश्यते, अत्रापि उभयपदवृद्धिः भवति। सूत्रनड इति पदद्वयमिति, तत्र उभयपदवृद्धिः तत्र विधीयते अनुशतकादीनां च इति सूत्रं वर्तते। अनुशतिकादीनां च इत्यनेन उभयपदवृद्धिः एवं तेन किं सिद्धं? सौत्रनाडिः इति सिद्धम्। अत्र वस्तुतः कथमस्ति? नडादिभ्यः फक् इति वर्तते। नडशब्दात् विधीयमानः फक् अत्र न भवति, तत्र नाडायनः इति रूपं वर्तते। नाडायनः नाडायनः इति उदाहरणं। नाम नडादिभ्यः फक्, तर्हि नड इति अन्ते यस्य कस्य सूत्र इति शब्दस्य तत्शब्दस्वरूपं सूत्रनड इति भवति। तर्हि नड इत्यनेन विधीयमानः यत् शब्दस्वरूपम् उपादाय, नाम नड इति शब्दस्वरूपम् उपादाय यः फग्विधिः आरब्धः सः तस्य नाम नड इत्यस्य तु भवति, तदन्तस्यापि नाम सूत्रनड इत्यस्यापि भवति इति आपत्तिः। एवम् अतिव्याप्तिः भवति अस्य नियमस्य। अतः वार्तिककारेण प्रत्ययविधौ अपि निषेधः उक्तः। एवं तर्हि प्रत्ययविधौ निषेधः उक्तः इति हेतोः अत्र प्रत्ययः विधीयते, इयं नाम फक् प्रत्ययः विधेयः, तर्हि विधीयते इति तत्र
इति प्रतिषेधः वक्तव्यः। तर्हि अत्र तत्र समासस्य प्रतिषेधः उक्तः, अत्र पक् प्रत्ययस्य नाम प्रतिषिध्यते। अनया रीत्या किं जातं, तस्य नियमस्य सङ्कोचः कृतः। नाम येन विधिस्तदन्तस्य इति सूत्रेण यदुक्तं तस्य सङ्कोचः इदानीम् अस्माभिः कृतः। परन्तु एवम् उच्यते चेत् किं भवति, एवं कथनेन क्वचित् क्लेशः भवति। एतावता यः विषयः उक्तः स ज्ञातः किल? एवं तर्हि इदानीम् अनया रीत्या येन विधिस्तदन्तस्य इति सूत्रस्य नाम इति नियमस्य सङ्कोचः अस्माभिः यथा प्रदर्शितः समासविधौ प्रत्ययविधौ क्लेशः इति, तर्हि क्वचित् एवं रीत्या इदानीम् अव्याप्तिः नाम यत्र अपेक्षते तत्र न सिद्ध्यति। पूर्वं किम् आसीत्, येन विधिस्तदन्तस्य इति सूत्रं यदा आरब्धं तत्र यत्र अनपेक्षितं तत्रापि अतिप्रसक्तिः, एवं यत्र नापेक्षितं तत्रापि प्रसक्तिः इति कृत्वा सङ्कोचः कृतः। सङ्कोचे कृते यत्र इदानीम् अपेक्षते तत्र न प्रवर्तते इति क्लेशः जातः। अतः पुनः तस्य नियमस्य सङ्कोचः वार्तिककारेण उक्तः। नाम एवमस्ति चेत् एवमपि भवद्भिः कर्तव्यं, किं समासप्रत्ययविधौ प्रतिषेधः उगिद्वर्णग्रहणवर्जम् इति। उगिद्ग्रहणं वर्णग्रहणं च वर्जयित्वा समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः। वस्तुतः तत्र एकमेव वार्तिकं भाष्ये दृश्यते, तत् खण्डशः तत्र प्रदर्शितं दीक्षितेन। एवं नाम समासविधौ प्रत्ययविधौ प्रतिषेधः उच्यते, अन्यथा किं भवति, सूत्रकारस्य न्यूनताम् अभिलक्ष्य वार्तिककारेण उक्तम्। एवं तत्र परिहाराय इति उक्तम् इति हेतोः एकमेव वार्तिकं खण्डशः तत्र केवलं तत्र व्याख्यासौकर्याय अथवा अवगमनाय, सर्वेषाम् अवगमनाय यथा सौलभ्यं स्यात् तद्वत् किं कृतं, दीक्षितेन खण्डशः वार्तिकं प्रदर्शितं। वस्तुतः तत्र एकमेव वार्तिकं, नाम उगिद्वर्णग्रहणं वर्जयित्वा समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः इति तत्र आसीत्। तर्हि उगिद् वर्णग्रहणं वर्जयित्वा नाम यत्र उगिद्ग्रहणं कृतं यत्र च वर्णग्रहणं कृतं तत्र तु समासप्रत्ययविधौ प्रतिषेधः न भवति। अतः तत् त्यक्त्वा नाम तत्र तु समासप्रत्ययविधौ अपि तदन्तविधिः भवति इत्यर्थः। अतः समासविधौ प्रत्ययविधौ यत्र प्रतिषेधः आसीत् तर्हि उगिद् विषये, उगिद् ग्रहण विषये, अनन्तरं वर्ण विषये, उगिद् विषये अनन्तरं वर्णग्रहण विषयेपि तत्र प्रतिप्रसवः क्रियते। नाम तत्रापि निषेधः प्राप्तः इति हेतोः। तत्र कश्चन प्रश्नः आगतः। कः प्रश्नः, एरचित्यपि प्रत्ययविधि तर्हि तत्र कथम्? अत एव भोः तत्र इदानीम् उच्यते, इदानीं तदन्तस्य ग्रहणं स्यात् इत्युक्ते यतोहि स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रं प्रत्याख्यातं भाष्ये। तर्हि तत्सूत्रं यदा प्रत्याख्यातं तर्हि तत् सूत्रमेव नास्ति, स्वम् इति कथम् अनुवर्तते? तर्हि यत् शब्दस्वरूपम् उपादाय यो विधिः आरभ्यते, यत् शब्दस्वरूपम् आदाय यो विधि आरभ्यते तत्र तदन्तस्यैव ग्रहणं भवति इति स्यात्। अतः एतद् वक्तव्यम्। अवगतं वा? अतः स्वस्य च रूपस्य इति तत्र यदस्ति तस्य इदानीं तत्र उच्यते। अनन्तरं द्वितीयः प्रश्नः, प्रश्नम् उपश्रितं तत्र श्रितादिप्रकृतिकसुबन्तैः इति अस्ति किल? अतः कृष्णम् उपश्रितम् इत्यत्र समासनिषेधः अस्ति एव, कृष्णोपश्रित इति न भवति। एवं तर्हि उगिद्वर्णग्रहणवर्जम्, अत्रापि एवमेव वक्तव्यम्। उगिच्च वर्णश्च उगिद्वर्णौ, उगिद्वर्णौ ग्रह्येते यस्मिन् इति उगिद्वर्णग्रहणम्। एवम् उगिद्वर्णग्रहणं वर्जयित्वा इत्यस्मिन् अर्थे नमुल् प्रत्ययः क्रियते द्वितीयायां च इति। उगिद्वर्णग्रहणं महोदय, हा लक्ष्मीनरसिंहः अस्मि। आमाम् एकवारं आम् कृष्णम् उपश्रुतः इत्यत्र
आम् कथं न समस्यते इति वाच्यताम्। तदेव श्रितादिप्रकृतिक इति अस्ति चेत् श्रितान्तं यत् प्रातिपदिकं नाम तैः साकं द्वितीयान्तं समस्यते इति उच्यते इति मन्यताम्। शब्दस्वरूपं नाम तत्रापि शब्दः कश्चन गृहीतः किल, शब्दस्वरूपं किञ्चित् अस्ति श्रित इति। तर्हि श्रितादिप्रकृतिकसुबन्तैः द्वितीयान्तं समस्यते इति तत्र अर्थः वर्णितः। तर्हि यदा एवं रीत्या अर्थः वर्णितः तर्हि एवमपि स्यात् यथा अस्माभिः तत्र द्वितीयान्तम् अन्ते इति तद्रीत्या तर्हि श्रितान्तप्रकृतिकं यत् सुबन्तं तैः साकं श्रितान्तप्रकृतिकसुबन्तं यद् वर्तते तैः साकम् अस्यापि नाम द्वितीयान्तस्य भवति इत्युक्ते तत्रापि पुनः निषेधः वक्तव्यः एव, यतोहि समासविधिः खलु, अतः तत्रापि तदन्तविधिः न प्रवर्तते। श्रितान्तेन साकं समासः न भवति, उपश्रितमिति श्रितान्तमस्ति। अवगतं लक्ष्मीनारायण महोदय? अवगतं महोदय, साधु। नाम तत्र उभयत्रापि वक्तव्यं, तत्र एकत्रैव इति नास्ति। अतः इदानीं उगिद्वर्णग्रहणवर्जम् इति अस्ति किल, तर्हि उगिद्वर्णग्रहणं वर्जयते इति उगिद्वर्णग्रहणवर्जम् इति नमुल् प्रत्ययः तत्र भवति, वर्जयित्वा इत्यर्थः। तर्हि उगिद्ग्रहणं वर्जयित्वा नाम यत्र उगिद्ग्रहणं वर्तते तद्वर्जयित्वा, यत्र वर्णग्रहणं च वर्तते तद्वर्जयित्वा समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः इत्युक्ते प्रतिप्रथमः क्रियते। समासविधौ प्रत्ययविधौ सर्वेषामपि यदा निषेधः जातः नाम तदन्तविधेः निषेधः जातः सर्वेषां, तत्र उगिद्वर्णविषये तु त्याज्यम् इति उक्तं। तर्हि तत्र तदन्तविधिः सिद्ध्यति। तत्र उदाहरणं दत्तं किमित्युक्ते पचन्तमतिक्रान्त। तत्र इदानीं प्रदर्शयामि भवतां कृते स्क्रीन् द्वारा साक्षादेव विलिख्य पश्यन्तु। उगिच्च वर्णश्च उगिद्वर्णौ गृह्येते यस्मिन् तद् उगिद्वर्णग्रहणम् उगिद्वर्णग्रहणं वर्जयते इति उगिद्वर्णग्रहणवर्जम् उगिद्वर्णग्रहणं वर्जयित्वा इत्यर्थः। तत्र पचन्तम् अतिक्रान्त एवं किल, पचन्तम् अतिक्रान्त इत्यत्रापि वस्तुतः अतिपचन्ति इति रूपम् अपेक्षते। एवम् उगितश्च इति एतत् नाम सिद्धं रूपमिदमेव, अतिपचन्ति इति। पचन्तम् अतिक्रान्त अतिपचन्ति। तत्र उगितश्च इति सूत्रमस्ति। किं कथयति? उगिदन्तात् प्रातिपदिकात् उगितश्च इति एकं सूत्रमस्ति स्त्रीप्रत्ययप्रकरणे। उगितश्च इति उगिदन्तात् प्रातिपदिकात् निभवति। एवं प्रत्ययविधौ तत्र प्रतिषेधः उक्तः। तर्हि पचन्तम् इत्यत्र तु पचत् इति शत्रुप्रत्ययः वर्तते। पचत् इति प्रातिपदिकं किल, पचत् इति शत्रुप्रत्ययान्तमस्ति। शत्रुप्रत्ययान्ते ऋकारः इति भवति इति उगित् भवति इदम्। एवं रीत्या वर्तते शत्रुप्रत्ययान्तः अयं पचत् शब्दः। तर्हि पचत् शब्दात् तु नीप् भवति उगिदन्तात् प्रातिपदिका, परन्तु उगिदन्तं यत् प्रातिपदिकं तदन्ते यस्य नाम अतिपचत् शब्दः वर्तते इदानीम्। एवं तस्य स्त्रियां वक्तव्यम् अतिपचत् इति। तर्हि अत्र तावत् अतिपचत् इत्यत्र नीप् न स्यात्। एवम् अतः उगिद्वर्णं यतोहि प्रत्ययः एव खलु, अतिपचत् इत्यस्मात् इदानीं नीप् विधेयः वस्तुतः, परन्तु अयं कदाचित् अयं प्रत्ययः न स्यात् नीप्। अवगतं? कारणं किम्? अस्माभिः तत्र उपरि किम् उक्तं? प्रत्ययग्रहणे प्रतिषेधः वक्तव्यः, प्रत्ययविधौ प्रतिषेधः वक्तव्यः। तर्हि प्रत्ययः एव खलु अत्र विधीयते, नीप् प्रत्ययः। अतः अत्र तावत् एवम् उक्तम्।
तर्हि अति पचन्ति अत्र समासविधिरपि वर्तते पचन्तम् अतिक्रान्ता इति समासोऽपि अस्ति किल तयोपि अत्र विधीयते तर्हि ञीप् न स्यात् इति कारणात् अत्र तावत् उगिद्वर्णग्रहणं वर्ज्यं तर्हि उगिद्ग्रहणम् अस्ति अत्र उगित् दृश्यते उगित् नाम अत्र पचत् इति यत् प्रातिपदिकमस्ति तत् शत्रुप्रत्ययान्तमस्ति तर्हि उगिद्वर्ण नाम उगिद्ग्रहणे तु उगिद्ग्रहणं वर्जयित्वा समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः इति कृत्वा अत्र सिद्ध्यति एवम् अतः अत्र ञीप् सिद्ध्यति इति आगतम् तर्हि अतिपचन्ति इति रूपम् अत्र उपरि वर्तते एव इदं तत् सिद्ध्यति एवम् अतः इदानीं वर्णग्रहणविषये अस्ति इदानीं पश्यन्तु अस्यापत्यम् इहि इति रूपं भवति अस्य इत्युक्ते अकारस्य अकारमात्रं तत्र वर्तते तर्हि अस्यापत्यम् इहि इत्यत्रैव इय स्यात् इति किल नाम अति इति दाक्षिः इत्यत्र यथा भवति तदन्तस्य ग्रहणं भवति नाम दाक्षिः इति अस्ति इदानीं दाक्षिः इति दक्षस्य अपत्यं पुमान् दक्षस्य अपत्यं पुमान् दाक्षिः इत्युच्यते दाक्षिः इति रूपं यदा साधनीयम् दक्षस्य अपत्यं पुमान् इति तर्हि अदन्तं षष्ट्यन्तप्रकृतिकम् अदन्तं यत् सुबन्तं ततः भवति एवं किल अतः किमुक्तम् अस्यापत्यम् इत्यत्रैव इय स्यात् यतोहि तदन्तग्रहणं नास्ति दाक्षिः इत्यत्रापि अपेक्षते तर्हि अस्यापत्यम् इहि इत्यत्र तु इहि सिद्ध्यति नाम षष्ट्यन्तप्रकृतिकम् अत इय इति सूत्रं भवति अत इय अत्र पश्यन्तु षष्ट्यन्तप्रकृतिकं यत् अदन्तं सुबन्तं यत् अदन्तं अदन्तात् इति तत्र अर्थः वर्णितः परन्तु किं स्यात् षष्ट्यन्तप्रकृतिक इति अस्ति किल षष्ट्यन्तप्रकृतिकम् इत्युक्ते अस्य अपत्यम् अस्य इति वर्तते इतोपि तत्र स्पष्टं भवति अस्य अकारस्य अह इत्युक्ते विष्णुवाचकः अकारः अत्र तर्हि अस्य अपत्यम् अत्र तावत् षष्ट्यन्तप्रकृतिकं यद् अदन्तम् इत्युक्ते इदम् अदन्तमिदं न भवति व्यपदेशोद्भावेन अत्र आनयम् तर्हि तदन्तात् इति अर्थः अनन्तरं स्वीक्रियते कुतः इत्युक्ते अत्र वर्णग्रहणम् अस्ति खलु अकारः इति तदन्तविधिः सिद्ध्यति अन्यथा समास अत्र प्रत्ययः विधेयः इकारः तर्हि प्रत्ययविधिः वर्तते तर्हि प्रत्ययविधौ तदन्तस्य प्रतिषेधः उच्यते चेत् दक्षस्य अपत्यम् इत्यत्र अदन्तम् इदं भवति न तु केवलम् अकारमात्रम् अतः अस्यापत्यम् इहि इत्यत्रैव इय स्यात् एवं दाक्षिः इत्यत्र अत्रापि अस्माभिः इय प्रत्ययः साधनीयः सः न भवति अवगतम् रीत्या अस्ति अत्र अयं विषयः अवगतो वा तत्र क्रमं पश्यन्तु येन विधिस्तदन्तस्य इति सूत्रे किं कृतं यत् शब्दस्वरूपम् उपादाय यः कश्चन विधिः आरभ्यते तर्हि तेन शब्दस्वरूपेण तस्य तदन्तस्य च ग्रहणं भवति इति वर्तते एवम् इदानीं तत्र केनचित् प्रश्नः कृतः खलु एरच् इति कथं तत्र एरच् इति यदि आरम्भे यद्यपि अस्माभिः उक्तं परन्तु अत्रापि एतदेव इकाररूपधातोः इकारान्तात् धातोः इति न भवति इकाररूपधातोः भवेत् तर्हि प्रत्ययविध तर्हि तदन्तादपि वक्तव्यः खलु तर्हि प्रत्ययविध उगित् वर्णग्रहणम् अस्ति खलु तत्र एरच् इति इकारः वर्णः गृहीतः अतः एव तत्र उदाहरणम् अस्माभिः आदौ उक्तं तत्तु सूत्रार्थबोधनाय अन्यथा तत्रापि न स्यात् इति एवञ्च
येन विधिस्तदन्तस्य इति तदन्तविधिः सर्वत्र प्राप्नोति तर्हि अनपेक्षितस्थलेषु अपि तस्य प्रवृत्तिर्भवेत्। प्रवृत्तिर्भवति चेत् कीदृशस्थलेषु समासविधौ प्रत्ययविधौ च क्लेशः आगतः। समासविधौ कुत्र यथा कृष्णं श्रितः कृष्णश्रितः इति भवति तद्वत् परमश्च असौ कृष्णश्च परमकृष्णः तं परमकृष्णम् इति यद्वितीयान्तान्तम् ततः श्रितादिप्रकृतिकसुबन्तैः तस्य समासः स्यात् तदन्तविधिग्रहणम् अस्ति खलु द्वितीयान्तान्तम् इति अस्ति। एवमेव परम कृष्णम् उपश्रित इत्यत्रापि न भवति। कुतः श्रितादिप्रकृतिकसुबन्तैः इत्युक्तं श्रितान्तप्रकृतिकसुबन्तैः इति नोक्तं। श्रितादिप्रकृतिकैः सुबन्तैः समस्यते द्वितीयान्तम्। एवं तर्हि उभयत्रापि तद् द्रष्टव्यम्। अतः समासविधिः वर्तते इति हेतोः समासविधौ तदन्तविधिः नास्ति। प्रत्ययविधिविषये कथम् आगतम् इत्युक्ते इदानीं पचन्तम् अतिक्रान्त इति विषये अस्माभिः प्रत्ययः कर्तव्यः। समासः अत्र वर्तते, प्रत्ययश्च विधीयते। तर्हि यदा पचन्ति पचत् इत्यस्य नाम शत्रन्तं यदस्ति शत्रुप्रत्ययान्तं ततः स्त्रीत्वविवक्षायाम् उगिद् वर्तते इति हेतोः। यतोहि तत्र ऋकार शत्रुप्रत्ययः कीदृशः भवति उगिद् भवति। अतः उगिदन्तात् प्रातिपदिकात् नीप् स्यात्। तर्हि पचत् इति यत् प्रातिपदिकमस्ति तद् उगिदन्तं प्रातिपदिकम् एवम्। अतः उगिदन्तात् प्रातिपदिकात् नीप् भवति। तर्हि नाम प्रत्ययविधिप्रतिषेधः तत्र वक्तव्यं किल अतिपचन्ति इत्यत्र उगितश्च इति नीप् न भवेत्। अतः प्रत्ययविधौ तदन्तविधेः प्रतिषेधः भवति इति कारणात्। प्रत्ययविधिविषये तु सूत्रनटस्य अपत्यमिति तत्र मया साक्षात् तत्रैव गतमिति। प्रत्ययविषये सूत्रनटस्य अपत्यं सौत्रनाडिः इति रूपं सिद्धान्तरूपं तदेव। परन्तु किं जायते यदा नडस्य अपत्यम् इत्यत्र नाडायनः इतिवत् नडादिभ्यः इति यथा प्रवर्तते तद्वत् नड इति शब्दस्वरूपम् उपादाय यः नडादिभ्यः इति यः विधिः आरब्धः सः तदन्तस्य नाम नडान्तस्यापि भवति। नडशब्दः अन्ते अस्ति तर्हि सूत्रनड इति शब्दादपि तत् स्यादिति तत्र प्रतिषेधः वक्तव्यः। अतः तत्र सूत्रनडस्य अपत्यं सौत्रनाडिः इति भवति, न तु सूत्रनाडायन इति अन्यथा रूपं तु न भवति। अनया रीत्या वर्तते। सौत्रनडायन इति वा किमपि अनिष्टमपि अस्माभिः नोच्चारणीयमिति सम्प्रदायः। तर्हि अनया रीत्या उक् नाम तत्र प्रत्याहारः गृह्यते। उक् इत्युक्ते उक् इति प्रत्याहारः। अत एव ऋकारः तत्र उक् इति प्रत्याहारे अन्तर्भवति खलु शत्रु इत्यत्र। एवञ्च समासप्रत्ययविधौ प्रतिषेधः यदि सर्वत्र उच्यते तर्हि अपेक्षितस्थलेष्वपि तदन्तविधिः न स्यात्। अतः पुनः तद्वारणाय सङ्कोचः क्रियते। किमित्युक्ते उगिद्वर्णग्रहणवर्ज्यम्। उगित् ग्रहणं यत्र वर्तते वर्णग्रहणं च यत्र वर्तते तत् त्यक्त्वैव अस्माभिः समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः। तर्हि उगिद्विषये तु अतिपचन्ति इति अस्माभिः उक्तम्। यथा तत्र पचत् इति शत्रुप्रत्ययान्तात् नाम उगिदन्तात् प्रातिपदिकान् नीप् भवति तद्वत् समासः तत्र क्रियते पचन्तम् अतिक्रान्त इति। तत्र अतिपचन्ति इत्यपि अपेक्षते। तत्र यद्यपि समासविधिः वर्तते प्रत्ययविधिश्च अस्ति तथापि तत्र अस्माभिः तदन्तविधिः स्वीक्रियते एव। नाम अतिपचत् इति शब्दः वर्तते, पचत् इति अन्ते अस्मात् इति तादृशम् अतिपचत् इति यद् उगिदन्तं तदन्तं यत् प्रातिपदिकम् अतिपचत् इति ततः अपि नाम अस्माभिः ज्ञविधिः स्वीक्रियते समासे। अनन्तरं वर्णविषये पश्यामश्चेत् वर्णविषयेपि त्यक्त्वा प्रत्ययविधेः प्रतिषेधः वक्तव्यः। अन्यथा किं भवति अस्यापत्यं नाम प्रत्ययविधौ तदन्तविधेः प्रतिषेधः उच्यते इति पूर्वम् उक्तं। तर्हि प्रत्ययविधौ तदन्तविधेः प्रतिषेधः अस्ति चेत् अत इ इति यत् सूत्रमस्ति षष्ट्यन्तप्रकृतिकं यददन्तं सुबन्तं षष्ट्यन्तप्रकृतिकं यत् सुबन्तं नाम अदन्तं प्रातिपदिकं ततः इय प्रत्ययो भवति। इत्युक्ते अस्यापत्यम् इः इत्यत्र केवलं मकारमात्रम् अस्ति, ततः इय प्रत्ययः स्यात् वर्णमात्रात्।
परन्तु सः अन्ते अदन्तं यत् प्रातिपदिकम् इत्यपि अर्थः तत्र अपेक्षते, अन्यथा दाक्षिः इति न सिद्ध्यति। कुतः? षष्ट्यन्तप्रकृतिकं यत् सुबन्तं तर्हि अस्य इति तु भवति सुबन्तं, परन्तु तदन्तं नाम अदन्तं यत् प्रातिपदिकं तर्हि अदन्तम् इति तु दक्ष इति अदन्तं भवति, तत्र न स्यात्, यतोहि प्रत्ययविधौ तदन्तग्रहणस्य प्रतिषेधः उक्तः। तर्हि अत्र तावत् वर्णग्रहणम् अस्ति। अत इय इति अकारः ह्रस्वकारः गृहीतः खलु, वर्णः गृहीतः, अतः वर्णविधिः अस्ति इति कारणात् वर्णग्रहणं वर्जयित्वा, यत्र वर्णग्रहणं कृतं तत्र वर्णग्रहणं वर्जयित्वा प्रत्ययविधिः प्रवर्तते, नाम तत्रापि प्रत्ययविधिः तदन्तग्रहणेपि प्रवर्तते इति हेतोः अत्र तदन्तविधिः स्वीकर्तव्यः। तेन दक्षस्य यथा अस्यापत्यम् इहि इत्यत्र अतयि इति सिद्ध्यति, तद्वत् दक्ष इति यद् अदन्तं वर्तते तत्रापि सिद्ध्यति, तदन्तग्रहणं सिद्ध्यति इति एतत् जातम्। अनन्तरं विरामोऽवसानम् अग्रिमसूत्रम्। एतत् तावत् सामान्यतया तत्र अवसानसंज्ञा उच्यते। विरामः अवसानं, वर्णानाम् अभावः अवसानसंज्ञा स्यात् विरामः इत्युच्यते। तर्हि विरामः इत्युक्ते विरम्यते अस्मिन् इति विरामः इति। विरम्यते अस्मिन् इति विरामः नाम विरमणं नाम क्रियायाः अभावः। एवम् इदानीम् अस्माभिः सुध्युवास्यः इति अस्ति, अथवा तदपेक्षया वाक् इति स्वीक्रियताम्। अनचिच इति अस्ति किल। अनचिच इति सूत्रेण किम् उच्यते? अचः परस्य यरः द्वेवास्तः न तु अचि। अचि परे अचि सति द्वित्वं न भवति, तेन अवसानेपि सिद्ध्यति। तेन वाक् वाक् इति तत्र द्वित्वं स्यात्। अनन्तरं तत्र रामात् इत्यत्रापि एतादृशस्थलेषु अपि द्वित्वं भवति। एवम् उक्तम्, अचः परस्य यरः द्वेवास्तः न तु अचि इति तत्र अवसानेपि द्वित्वं सिद्ध्यति इत्युक्तम्। अवसानं नाम ततः परं, विरमणं नाम क्रियायाः अभावः, ततः परं तत्र वर्णोच्चारणं नास्ति इति। वर्णोच्चारणरूपक्रियायाः अभावः अस्ति, तदेव लिखति वर्णानाम् अभावः अवसानसंज्ञा स्यात्। रामः ग्रामं गच्छति, अत्र वाक्यं सम्पूर्णं। ततः परं वर्णोच्चारणक्रियायाः अभावः इत्युक्ते तत्र विरामः जातः। एवं तद्रीत्या एवञ्च तर्हि वर्णानाम् अभावः अवसानः इत्युक्ते वर्णानाम् अभावः कुत्र इत्युक्ते उच्चारणक्रिया क्रियते खलु, तत्र यत्र अस्माभिः नाम एतत् पूर्णं जातमिति तत्र अभावः क्रियते, अवसानं क्रियते, तदेव अवसानसंज्ञा इत्युच्यते। एवं तद्लिखितं विरम्यते अस्मिन् इति विरामः। सामीपिके अधिकरणे गहि भवति विरमणं क्रियायाः अभावः, स च शब्दशास्त्रप्रस्तावात् वर्णानाम् उच्चारणभावात्मक एव लभ्यते इति। एवञ्च यस्मिन् वर्णे उच्चारिते सति अव्यवहितोत्तरकाले वर्णान्तराणाम् उच्चारणाभावः। इदानीं तर्हि रामः ग्रामं गच्छति, अनन्तरं द्वितीयं वाक्यमस्ति सः बहु शीघ्रमेव ग्रामं प्राप्तवान् इत्युक्ते तर्हि भवतां प्रश्नः स्यात्, अत्र तु अभावः नास्ति खलु वर्णानां, द्वितीयं वाक्यम् आरब्धं, तर्हि तत्र अवसानं कथं भवति? पूर्णविराम इति चिह्नं दीयते किल वाक्यं समाप्यते चेत्। तत्र कथम् इत्युक्ते अव्यवहितोत्तरकालवर्णान्तराणाम्। एवं पौस् इत्युक्ते पूर्णविरामः इत्युच्यते खलु, फुल् स्टाप् इति। पौस् इति नास्ति, फुल् स्टाप् इति। राम गोस् टु विलेज्, फुल् स्टाप् दीयते इति रीत्या। ही रीच्ड् वेरि फास्ट् इति किमपि तत्र वक्तव्यं, नाम शीघ्रमेव तत्र प्राप्तवान् इति। तर्हि तद्रीत्या इदानीं किं क्रियते, अथवा बाय द टाइम इति, नाम समयात् प्रागेव प्राप्तवान् इति द्वितीयं वाक्यं, नाम तत् सम्बद्धमेव, तथापि अव्यवहितोत्तरकाले उच्चारणाभावः स्यात्, नाम तत्र कश्चन विरामः स्वीक्रियते, किञ्चित् स्थगनं भवति। रामः ग्रामं गच्छति, एतदेव सन्निधिः इत्युच्यते। नाम किमित्युक्ते रामः, इदानीं मया उक्तं रामः इति, अनन्तरं कालान्तरे उच्यते निमेषपञ्चकात् परं ग्रामः ग्रामम् इति, अनन्तरं सायङ्काले उच्यते गच्छति, तर्हि वाक्यार्थबोधः न भवति। एवम् अतः अविलम्बेन उच्चारणं यत्र भवति तत्रैव एतदेव आसक्तिः इति तत्र न्यायशास्त्रे उच्यते। पदानाम् अविलम्बेन उच्चारणम्, आकाङ्क्षा योग्यता आसक्तिः तात्पर्यम् इति। तर्हि अविलम्बेन उच्चारणम् इत्युक्ते तत् अव्यवहितोत्तरकाले
ततः परमुच्चारणस्य अभावः नाम रामः ग्रामं गच्छति इति एवं सन्निधि इत्युक्ते सन्निहितत्वम् आसक्तिः इति खलु उच्यते वर्णानाम् अविलम्बितोच्चारणम् इति रामः तत्र इदमेव उदाहरणं दत्तं प्रातःकाले आगत्य रामः इति उक्तवान् मध्याह्ने आगत्य ग्रामम् इति उक्तवान् सायङ्काले पुनः गच्छति इति कथयति चेत् वाक्यार्थबोधः जायते वा रामः ग्रामं गच्छति इति वाक्यं नैव सम्पन्नं खलु अतः शाब्दबोधः नैव उत्पद्यते तत्र एतत् सहकारिकारणम् उच्यते इति विषयान्तरं प्रति अस्माभिः गतं परन्तु सामान्यतया उदाहरणाय मया सूचितं तर्हि किं भवति रामः ग्रामं गच्छति अथवा गतवान् शीघ्रमेव ग्रामं प्राप्तवान् इति द्वितीयं वाक्यं यदस्ति तत्र कश्चन कालः अस्माभिः स्थगनं क्रियते किञ्चित् कालं यावत् स्थगनं क्रियते तदेव तत्र उच्यते एवञ्च तर्हि अन्त्यवर्ण गच्छति इत्यत्र यः वर्णः वर्तते नाम इकारः तदेव अवसानसंज्ञा तत्र विरामः जातः ततः परम् उच्चारणाभावः नाम किञ्चित् कालम् उच्चारणाभावः ततः परं द्वितीयं वाक्यम् अतः तत्र अस्माभिः फुल् स्टॉप लिख्यते विरामचिह्नं भवति किल तद् दीयते तद्रीत्या अस्ति अनन्तरं परः सन्निकर्षः संहिता इति परः तत्र वर्णानां नाम यस्मिन् उच्चारिते सति वर्णान्तराणाम् उच्चारणाभावः सः अन्त्यवर्णः अवसानसंज्ञकः इति एतदस्माभिः विवरणं तत्र दत्तं तत्र बालमनोरमायामपि इदं लिखितं नाम सुलभतया तत्र ज्ञातुं शक्यते भवद्भिः अनन्तरं परः सन्निकर्षः संहिता इति संहिता संज्ञा उच्यते इदानीम् एतत् सर्वं केवलं तत्र संज्ञानां प्रस्तावः अत्र क्रियमाणमस्ति एवं वर्णानाम् अतिशयितः सन्निधिः संहितासंज्ञस्य सन्निकर्षः इति अस्ति किल तेन सन्निकर्षः नाम सामीप्यं सन्निकर्षः नाम सामीप्यम् इत्युक्ते एकदा प्रसङ्गेन मया उक्तमासीत् अर्धमात्राकालिकव्यवधानं तु वर्णोच्चारणे अपेक्षते एव किं तत्र अर्धमात्राकालिकव्यवधानं सोढव्यमेव अन्यथा अस्माभिः वर्णानाम् उच्चारणं कर्तुं न शक्यते इदानीं रामः ग्रामं गच्छति तर्हि रा इति आकारात् परं मकारः यदा उच्चार्यते तदानीं मध्ये अर्धमात्राकालिकव्यवधानं सोढव्यम् अन्यथा किं भवति भवद्भिः बहुभिः चित्रं तत् दृष्टं स्यात् तारे जमीन् पर तत्र कश्चन बालकः भवति खलु सः वक्तुं तस्य पुरतः एकस्य वर्णस्य उपरि वर्णाः तत्र एवं भवन्ति यदि केचित् स्मरेयुः तारे जमीन् पर इति नाम सः वक्तुमेव नाम तस्य नर्तनं भवति बहूनां वर्णानां कथम् उच्चारणीयम् एवं किल तत्र इदम् उदाहरणं तत्र वक्तुं शक्यते अर्धमात्राकालिकव्यवधानं तत्र तेन नानुभूयमानमासीत् अतः सः उच्चारणे क्लेशम् अनुभवति स्म कथं मया वक्तव्यम् एवम् अतः अर्धमात्राकालस्य व्यवधानं सोढव्यम् इति अतः अर्धमात्राकालिकव्यवधानं नाम सन्निहितिः इत्युक्ते अतीव सन्निकटं नाम भवति तदेव तत्र वर्णानाम् अतिशयितः सन्निधिः यः भवति सः सन्निधिरपि अर्धमात्राकालिकव्यवधानयुतः एव भवति अन्यथा तत्र वर्णस्य उपरि वर्णान्तरं कथम् उच्चार्यते एवम् अतिशयितः इत्यस्य अतीव सामीप्यमुक्ते परन्तु अर्धमात्राकालिकव्यवधानं तत्र स्यात् इति तत्रैव संहिता इत्युच्यते अतः केनचित् तस्मिन् दिने पृष्टमासीत् यदा पाठः आसीत् कदाचित् नाम संहितायाः अभावात् तत्र कुत्रचित् प्रसङ्गः आगतः अतः सन्धिः नाम यणादेशः न भवति इति किमपि कस्मिंश्चित् प्रसङ्गे मया इदानीं विस्मृतम् एकस्यां कक्षायां प्रायः गणेशतिवारी-महोदयेन वा केनचित् पृष्टमासीत् अतः संहिता नाम का इत्युक्ते परस्सन्निकर्षः संहिता उच्यते अर्धमात्राकालिकव्यवधानात् किञ्च तत्र मया इदमपि समाहितं तत्र वाक्ये तावत् साविवक्षाम् अपेक्षते इत्यस्ति किल अतः संहिता तावत् एकपदे नित्या भवति धातु उपसर्गयोः कार्ये कर्तव्ये नित्या भवति समासेपि नित्या भवति परन्तु वाक्ये तु विवक्षाम् अपेक्षते अतः रामः ग्रामं गच्छति यदा अस्माभिः निधानेन उच्यते रामः ग्रामं गच्छति यदि संहिताया तत्र विवक्षा अस्माकं वर्तते चेत् रामो ग्रामं गच्छति इति सन्निहिततया अस्माभिः तत्र वक्तुं शक्यते इति तत्र वर्तते एवञ्च वर्णानाम् अतिशयितः सन्निधिः संहितासंज्ञा स्यात् इत्युच्यते अनन्तरं पदसंज्ञाविषये प्रस्तावः क्रियते सुप्तिङन्तं पदं सुबन्तं च तिङन्तं च पदसंज्ञं स्यात् इति अस्ति
सुप् च तिङ् च सुप्तिङ्गौ सुप् च तिङ् च सुप्तिङ्गौ अन्ते यस्य तत् सुप्तिङ्गं तम् इति सुप्तिङन्तम् इति आगच्छति सुप्तिङ्गौ अन्ते यस्य तत् सुप्तिङन्तं तदेव भवति पदम् इति नाम इदानीं सुबन्तं वा तिङन्तं वा यस्य अन्ते भवति सुप् यस्य अन्ते वर्तते तिङ् च यस्य अन्ते भवति तत् सुबन्तं तिङन्तम् इति उच्यते तस्यैव पदसंज्ञा इत्युच्यते यथा रामः राम इति प्रातिपदिकं सु इति अन्ते वर्तते तर्हि एतत् सम्पूर्णं सुबन्तं वर्तते एतस्य पदसंज्ञा रामः इत्यस्य पदसंज्ञा वर्तते एवम् एवमेव तिङन्तं द्रष्टव्यं चेत् गच्छति गम् लट् तिप् इत्यादि रीत्या प्रक्रिया क्रियते चेत् गच्छति इति भवति तर्हि गमधातोः तिप् इति पठति इति वर्तते पठ इति धातुः ततः तिप् प्रत्ययः मध्ये शब्दादि विकरण प्रत्ययः प्रक्रिया भवति आहत्य पठति इति यत् तिङन्तं नाम तिङ् अन्ते यस्य पठ इति धातोः तत् सम्पूर्णं स्वरूपं भवति तिङन्तं तस्य पदसंज्ञा उच्यते एवञ्च सुबन्तं च तिङन्तं च पदसंज्ञं स्यात् इति सुलभतया अत्र उच्यते अनन्तरं अन्तग्रहणं किमर्थम् इति भवतां तत्र प्रश्नः सर्वेषाम् प्रत्ययग्रहणे तदन्तग्राह्य इति इत्यनेन प्रत्ययग्रहणे तदन्तग्राह्य इत्यनेन प्रत्ययग्रहणे तदन्ताग्राह्य इति अस्ति किल तर्हि स्वतः तत्र ग्रहणम् अस्ति अतः अन्तग्रहणम् अस्ति चेदपि अत्र यत् अन्तग्रहणं कृतं तद् व्यर्थीभूय किं ज्ञापयति संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति एका परिभाषा अस्ति भवद्भिः किञ्चित् उच्चस्तरीयः प्रश्नः पृष्टः सर्वेषां तत्र बोधगम्यः स्याद् वा न वा सुलभतया कथयामि तदपि अवश्यम् अवगमः भविष्यति क्लेशः कोऽपि नास्ति प्रत्ययग्रहणे तदन्ताग्राह्य इति एका परिभाषा अस्ति तर्हि प्रत्ययग्रहणे तदन्ताग्राह्य इत्युक्ते अत्र सुप् इत्युक्ते प्रत्ययः सुप् इत्यनेन सु केवलं सप्तमी बहुवचनम् इति नास्ति सु इत्यारभ्य सुप् पर्यन्तं प्रत्याहारः तिङ् इत्यनेन ति तिप्तजि इत्यारभ्य इड्वहि महिङ् इति 18 प्रत्ययानां संग्रहः क्रियते तर्हि सुबन्तं तिङन्तं नाम यत्र प्रत्ययस्य ग्रहणं क्रियते तत्र तदन्तग्रहणं भवत्येव इति अस्ति तर्हि तत् परिभाषेयैव अन्तग्रहणं सिद्ध्यति चेत् सुबन्तं तिङन्तं पदसंज्ञं स्यादिति सुप्तिङ्गौ पदम् इति वक्तुं शक्यमासीत् किमर्थम् अन्तग्रहणम् इत्युक्ते अत्र अन्तग्रहणेन किं ज्ञायते अन्यत्र एतद्विहाय संज्ञाविधौ यत्र संज्ञा विधीयते तत्र प्रत्ययग्रहणे तदन्तस्य ग्रहणं न कर्तव्यम् किं तत्र फलम् इत्युक्ते नाम संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति ज्ञाप्यते तेन इदानीं तरप्तमौ घ इति तरप्तमौ घ इति तरप् अनन्तरं तमप् तरप्तमौ घ इति तरप् अनन्तरं तमप् इत्यनयोः घ इति संज्ञा कृता तर्हि तत्र तरबन्तस्य संज्ञा नास्ति तरप् तमप् इति अनयोः घ संज्ञा क्रियते तरबन्तस्य तमबन्तस्य तत्र घ संज्ञा न क्रियते इति अन्तग्रहणेन ज्ञाप्यते इति एतादृशरीत्या तत्र वर्तते अवगतं वा गणेशजी आं महोदय अवगतं धन्यवादः अनन्तरं एतद् संज्ञाप्रकरणमध्ये समापयामः किञ्चित् 15 निमेषाः इतोपि भवद्भिः दीयन्ते चेत् सर्वेषां तत्र अङ्गीकारः अस्ति वा यतोहि श्वः तावत् अस्माभिः विरामः स्वीक्रियते सप्ताहे एकं दिनम् अतः भवद्भिः यदि इष्यते चेत् अङ्गीक्रियते अस्माभिः एवं किल अङ्गीक्रियते अस्माभिः एवम् एवं तर्हि इदानीं अत्रैव कश्चन विषयः वर्तते हलोऽनन्तराः संयोगः इति हलः अनन्तराः संयोगः इति पदच्छेदः हलः इति बहुवचनमस्ति हलः कीदृशः हलः इत्युक्ते अनन्तराः हलः संयोगः संयोगसंज्ञा स्यात् तर्हि तत्र कथं लिखितम् अज्भिः अव्यवहिता हलः संयोगसंज्ञा स्युः इति तत्र एतत् ज्ञातव्यम् नाम अन्तरशब्दः अत्र व्यवधानार्थे वर्तते अनन्तराः इत्यस्ति अविद्यमानम् अन्तरं नाम व्यवधानम् अन्तरशब्दः व्यवधानपरं तर्हि अविद्यमानम् अन्तरं नाम व्यवधानम् अविद्यमानं व्यवधानं येषाम् अथवा अविद्यमानम् अन्तरं येषाम् अनन्तराः इति वर्तते नयास्त्यर्थानां बहुव्रीर्वाच्य वाच्योत्तरपदलोपः इति अविद्यमानः पुत्रः अपुत्रः इति यदुच्यते तद्वत्
अविद्यमानम् अन्तरं येषां तद्रीत्या विद्यमानपदस्य लोपः भवति तर्हि अनन्तरं अन्तर इति अस्ति अतः तत्र नै भवति इति हेतोः अनन्तर इति आगच्छति एवं लुट् भवति मध्ये अनन्तर इति तर्हि किं जातम् अविद्यमानमन्तरं येषाम् इति अनन्तराः हलः इति बहुवचने अस्ति इति कारणात् अनन्तराः इति बहुवचने वर्तते तर्हि अन्तरं नाम व्यवधानं व्यवधानं केन भवति व्यवधानं सर्वदा विजातीयेनैव भवति एवं किल इदानीं द्वौ मित्रौ वर्तेते मध्ये कश्चन शत्रुः आगत्य विजातीयः आगत्य उपविशति चेत् तेन व्यवधानं भवति द्वौ पुरुषौ वर्तेते मध्ये स्त्री आगत्य उपविष्टा अथवा द्वे स्त्रियौ वर्तेते मध्ये पुरुषः आगत्य उपविष्टा तर्हि व्यवधानं जातं नाम विजातीयेनैव सर्वत्र लोके किं भवति विजातीयेनैव तत्र व्यवधानम् अङ्गीक्रियते अतः अत्र हलः ये वर्तन्ते हल्वर्णाः तेषां तत्र संयोगसंज्ञा कदा उच्यते यदा विजातीयेन तत्र व्यवधानं नास्ति तर्हि हलः विजातीयाः के भवन्ति हलां तत्र विजातीयाः के भवन्ति इत्युक्ते अज्वर्णाः हल्वर्णानां विजातीयाः अज्वर्णाः एवं किल तर्हि यदा अज्वर्णेन व्यवधानं नास्ति अविद्यमानम् अन्तरं नाम व्यवधानं येषां हलां केन विजातीयेन अज्वर्णेन अतः तत्र वृत्तिः लिखिता अज्भिः अव्यवहिताः ये हलः सन्ति तेषां संयोगसंज्ञा उच्यते इदानीं पश्यन्तु रक्त इति वर्तते तत्र स्क्रीन् द्वारा प्रदर्शयामि रक्त इत्यत्र कथं वर्तते अनुपूर्वीः अनन्तरं इति अत्र संयोगसंज्ञा ककार तकारयोः वर्तते एवमेव पश्यन्तु कृत्स्नम् इति उच्यते कृत्स्नम् इति अस्ति तत्रापि कथमस्ति इति अत्र तावत् तकार सकार नकार इति वर्णत्रयस्य एतद् वर्णत्रयस्य अत्र तावत् संयोगसंज्ञा अत्र तावत् वर्णद्वयस्य संयोगसंज्ञा एवमस्ति अवगतम् तर्हि अत्र भवद्भिः एतत् ज्ञातव्यम् त्रयाणां तत्र बहुवचनम् अस्ति इति हेतोः त्रयाणामेव भवति वा अथवा द्वयोरपि संयोगः अत्र तावत् द्वौ एव वर्तते ककार तकार अनयोर्मध्ये अज् नास्ति इदानीं रेफ अनन्तरं ककारः अत्र तावत् किमस्ति रेफककारयोर्मध्ये विजातीयेन अकारेण तावत् व्यवधानमस्ति अत्र ककारः वर्तते पुनः तकारः अस्ति अत्र विजातीयेन ऋकारेण व्यवधानमस्ति अतः अत्रापि न भवति अतः तत्र हलः इति बहुवचनमस्ति चेत् संशयः भवति खलु अत्र संयोगसंज्ञा न स्यात् रक्त इत्यत्र द्वयोरेव तत्र हलौ द्वौ एव हलौ वर्तेते तर्हि द्वयोरेव हलौः कथं तत्र संयोगसंज्ञा वक्तव्या इत्युक्ते एवं रीत्या तत्र समासः वक्तव्यः किमित्युक्ते हलौ च हलश्च हलौ च हलश्च हलः इति बहुवचनम् एकशेषः क्रियते हलौ च हलश्च इति एकशेषः अत्र क्रियते तेन हलः इति बहुवचनं भवति तेन द्वयोरपि संज्ञा भवति इत्यस्ति तत्र समुदायस्यैव तर्हि अपरः प्रश्नः भवति किं तत्र एकैकस्य नाम इदानीं तकार सकार नकार इति त्रयः वर्तन्ते त्रयाणां समुदितानां तत्र संयोगसंज्ञा अस्ति वा अथवा तत्र एकस्य तकारस्य एव संयोगसंज्ञा अस्ति वा इत्युक्ते समुदायस्य इयं संज्ञा क्रियते एवं महासंज्ञा वर्तते संयोगः इति महासंज्ञा अतः समुदायस्य इयं संज्ञा क्रियते न तु
एकैकस्य वर्णस्य। यद्यपि समुदाये अवतरन्ति प्रत्येकमपि वर्णे भवति, परन्तु संयोगः नाम द्वयोरेव वक्तव्यः। अयमनेन संयुक्तः तकारः सकारेण संयुक्तः सकारश्च तकारेण संयुक्तः इति द्वौ वर्तेते चेदेव संयोगः वक्तुं शक्यते। संयोगोऽपि द्विष्टः किल, अतः ककार तकारयोरपि सिद्ध्यति तकार सकार नकार इति। यत्र बहवः हलः संयुक्ताः तत्रापि, अनन्तरं यत्र द्वौ हलौ वर्तेते तत्रापि सिद्ध्यति इति। प्रत्येकम् इति तु प्रत्येकमिति संज्ञा नास्ति इति। कथमित्युक्ते इदानीं सुदृशद् इति अस्ति, सुदृशत् प्रासादः इति। यदि प्रत्येक इदानीं द्वयोरपि संयोगसंज्ञा अस्ति किल, तकार पकार अत्र वर्तते। सुदृशत् प्रासाद इत्यत्र यद्यपि उच्यते, परन्तु केवलं तकारमात्रस्य संयोगः उच्यते चेत् संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति। सुदृशत् प्रासाद इत्यत्र संयोगान्तस्य लोपः, संयोगान्तस्य लोपः इति। अनेन सूत्रेण तकारस्य लोपः स्यात् अस्य तकारस्य। यतोहि संयोगसंज्ञा एकस्य वर्णस्यापि अस्ति, तर्हि पदान्तेयं विद्यमानः सकारः, तर्हि संयोगान्तं यत् पदं तदन्तस्य, संयोगान्तं यत् पदं तदन्तस्य नाम तकारस्य लोपः स्यादिति स्यात्। वस्तुतः अत्र कथं स्यात्, सुदर्शन्ति इति किमपि कश्चन शब्दः अस्ति चेत् इदानीम् अत्र तकारस्य वक्तुं शक्यमासीत्, परन्तु पकारः अत्र सुदृशत् प्रासाद इत्यत्र यद्यपि पकारः वर्तते तकारस्य अस्ति, परन्तु संयोगसंज्ञा उभयोरपि वर्तते इति तादृशरीत्या भवति। एवम् एते विषयाः अत्र सूत्रे वर्तन्ते। तर्हि हलः अनन्तराः संयोगः इति। अज्भिः अव्यवहिताः हलः संयोगसंज्ञा स्युः। अज्भिः इति कथं प्राप्तम् इत्युक्ते अन्तरशब्दः व्यवधाने वर्तते। अन्तरशब्दः व्यवधानवाची खलु अत्र, तर्हि अन्तर इत्यनेन व्यवधानम् उच्यते। व्यवधानं च विजातीयेनैव भवति। एवं तर्हि विजातीयेनैव भवति इत्युक्ते हलां तावत् विजातीयवर्णाः भवन्ति, अज्वर्णाः। सुदृशत् इति प्रासादः इति तदेव सम्यक् दृश्यमानम् इति अस्ति। इदानीं किं जातम् इत्युक्ते विजातीयेनैव व्यवधानं भवति इति हेतोः, नाम यत्र हल्वर्णाः संयुक्ताः मध्ये अज्वर्णेन व्यवधानं नास्ति तत्र संयोगसंज्ञा उच्यते। तर्हि तत्र प्रश्नः आगतः, हलः इति बहुवचननिर्देशः त्रयाणां यत्र नाम हलां संयोगः दृश्यते तत्रैव, नाम यत्र व्यवधानम् अकारेण नास्ति तत्रैव संयोगसंज्ञा भवति वा? तथा सति रक्तवर्ण इत्यादिषु संयोगसंज्ञा न स्यात् यत्र द्वौ हलौ संयुक्तौ इत्युक्ते तत्र एवं क्रियते। हलश्च नाम हलौ च हलश्च हलः इति एकशेषः स्वीक्रियते, अतः यत्र द्वौ हलौ अपि वर्तेते तत्रापि संयोगसंज्ञा भवति। यत्र त्रयः हलः वर्तन्ते तत्रापि संयोगसंज्ञा भवति। तस्य फलं सुदृशत् प्रासाद इत्यत्र तकार, किञ्च इयं तावत् समुदायस्य संज्ञा। कुतः महासंज्ञा वर्तते, टी घु भ इति वत् लघ्वी संज्ञा नास्ति, संयोगः इति महती संज्ञा अत्र महासंज्ञा कृता। तर्हि महासंज्ञायाः बलेन समुदाये एव अस्य प्रवृत्तिः भवति इति हेतोः यत्र द्वयोः समुदायः वा त्रयाणां वा समुदायः अस्ति तत्रैव संयोगसंज्ञा वक्तव्या। प्रत्येकं वर्णस्य संयोगसंज्ञा वक्तुं न शक्यते इति। इदानीं समूहः इत्युच्यते चेत् तत्र त्रयः वा द्वौ वा भवति चेत् अनयोः समूहः इत्युच्यते। तत्र एकस्य समूहः इति नास्ति खलु, अत्र द्वयोः युगपत् समूहः इति वर्तते, परन्तु एकस्य नास्ति। तदेव उच्यते व्यासज्यवृत्तिः इति। संयोगः अत्र वर्तते किल, संयोगसंज्ञा वर्तते, संयोगसंज्ञा तद् व्यासज्यवृत्तिः इत्युच्यते। व्यासज्यवृत्तिः इत्युक्ते एकत्र अवर्तित्वे सति उभयत्र वर्तित्वम् इति। तत्र यदि इच्छन्ति चेत् तदपि प्रदर्शयामि। व्यासज्यवृत्तिः, व्यासज्यवृत्तिधर्मः वर्तते अत्र। व्यासज्यवृत्तिः कथम् इत्युक्ते एकत्र अवृत्तित्वे सति
एकत्र अवृत्तित्वे सति उभयत्र वृत्तित्वम् उभयवृत्तित्वम् अथवा उभयत्र वृत्तित्वम्। इदानीं पश्यन्तु, एकत्र अवृत्तित्वे सति नाम ककारः वर्तते, तत्र एकत्र तावत् अवृत्तित्वे सति उभयत्र नाम मिलित्वा तावत् उभयत्र वृत्तित्वं नाम संयोगः अनयोर्मध्ये वर्तते, अयमपि अयमपि। तर्हि समुदायस्य संज्ञा इति मया उक्तं खलु, तस्य नाम व्यासद्वृत्तिः। एकत्र अवृत्तित्वे सति उभयत्र वृत्तित्वं, केवलं तत्र तकार एव संयोगसंज्ञा इति, संयोगसंज्ञा तकारमात्रस्य नास्ति। यदा तकारसकारः अथवा तकारसकार नकार इति त्रयः अथवा द्वौ तत्र यदा तेषां मेलनं भवति द्वयोः त्रयाणां वा, तदानीमेव तत्र संयोगसंज्ञा उच्यते इति अयमेकः विषयः। अनन्तरं ह्रस्वं लघु संयोगे गुरु, ह्रस्वं लघु लघु संज्ञा उच्यते। ह्रस्वम् इत्युक्ते इदानीं ह्रस्ववर्णः उच्चार्यते, अकारः इकारः इत्यादीनां तेषां लघु संज्ञा उक्ता। एवम् अनन्तरं संयोगे तु गुरुसंज्ञकः भवति। संयोगे गुरु इत्यत्र लघु इति नाम यद् वर्तते, नाम ह्रस्वम् इति अनुवर्तते, तत्र संयोगे तु सः गुरुसंज्ञः भवति संयोगे परे। इदानीम् अर्कः इति अस्ति, अकारः रेफः ककार अर्कः इति। तर्हि अर्कः इत्यनेन अथवा सूर्यः यत्किमपि वा स्वीक्रियताम्, तत्र संयोगे नाम यत्र संयोग रक्त इत्येव इदानीम् अस्माभिः प्रदर्शितं, तर्हि रक्त इत्यत्र संयोगः परत्वेन अस्ति इति हेतोः अयं नाम रेफात् परत्वेन विद्यमानः यः अकारः अस्ति सः लघु न भवति, सः गुरुसंज्ञकः भवति। अनन्तरं दीर्घञ्च, दीर्घञ्च नाम दीर्घञ्च गुरुसंज्ञः स्यात्, दीर्घस्यापि गुरुसंज्ञा उच्यते इति। एवञ्च ह्रस्वं लघु संयोगे गुरु दीर्घञ्च इति संज्ञाप्रकरणम्। एतावता अस्माकं संज्ञाप्रकरणं सम्पन्नं समाप्तम् इति। अद्य ये विषयाः उक्ताः तेषां संक्षेपेण पुनः एकवारं निदर्शनं क्रियते। संज्ञाप्रकरणम् अद्य सम्यक् समीचीनसमये समाप्तः, नाम शनिवासरे। तर्हि किं भवति, रविवासरः श्वः विरामः किल, श्वः भवद्भिः सम्पूर्णं नाम एकवारम् अवलोकयितुं शक्यते यद्यत् पाठितं, तेन भवतां रिविजन् आवृत्तिः कर्तुं शक्यते, रिवैस् कर्तुं शक्यते सर्वं। किं नाम इदानीं येन विधिस्तदन्तस्य इति सूत्रे विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति यदारब्धं, तत्र एवमुक्ते सति अतिप्रसक्तिः भवति तस्य नियमस्य, नाम तस्य सूत्रस्य अतिप्रसङ्गः समासविधौ प्रत्ययविधौ च यत्र अपेक्षा नास्ति तदन्तविधेः तत्रापि तदन्तविधिः प्रसज्येत इति कृत्वा वार्तिककारेण तत्र नियमनं कृतं, संकोचः कृतः। समासविधौ प्रत्ययविधौ च प्रतिषेधः वक्तव्यः तदन्तविधेः। तर्हि समासविधौ कुत्र इत्युक्ते यथा कृष्णं श्रितः इत्यत्र द्वितीयाश्रितातीत इत्यादि समासः प्रवर्तते, तद्वत् परमकृष्णं श्रितः इत्यत्र वा अथवा कृष्णम् उपश्रितः इत्यत्र वा द्वितीयाश्रितातीत इति समासः न भवति इति तत्र वारितं। यतोहि तत्र वार्तिकं वर्तते समासविधौ तदन्तविधेः प्रतिषेधः। अनन्तरं तत्रैव समासविधौ प्रत्ययविधौ अपि प्रतिषेधः वक्तव्यः। कथं नाम यथा तत्र नडादिभ्यः फक् इति नडस्य अपत्यं गोत्रापत्यं नाडायनः इति भवति, तद्वत् सूत्रनडस्य अपत्यमिति नड इति इत्यस्मात् यः विधिः उक्तः, नाम फक् इति विधिः, फक् प्रत्ययविधिः उक्तः, सः प्रत्ययविधिः नडान्तात् शब्दात् न भवति इति। एवं तर्हि नडादिभ्यः फक् इति तत्र न प्रवर्तते, सूत्रनडस्य अपत्यं सौत्रनाडिः इति अतैः तत्र भवति, अनुशतिकादीनां च इति उभयपदवृद्धिश्च भवति। तत्र समासप्रत्ययविधौ प्रतिषेधः इत्यत्र समासश्च प्रत्ययश्च समासप्रत्ययौ तयोः विधिः समासप्रत्ययविधिः तस्मिन् समासप्रत्ययविधौ प्रतिषेधः नाम पूर्वस्मात् अनुषज्यते किम् इत्युक्ते तदन्तम् इति। तर्हि समासप्रत्ययविधौ तदन्तग्रहणस्य प्रतिषेधः वक्तव्यः इति वार्तिकार्थः सम्पद्यते। एवमुक्तेपि यत्र तु तदन्तविधिः समासविधौ प्रत्ययविधौ च अपेक्षते तत्र क्लेशः स्यात्, अतः पुनः अस्य नियमस्य संकोचः क्रियते, अथवा यत्र न प्राप्नोति तत्र प्रतिप्रसवः क्रियते तदन्तविधेः। कथमित्युक्ते उगिद्वर्णग्रहणवर्ज्यम्। एवं उगिद्ग्रहणं वर्णग्रहणं च यत्र वर्तते तद् वर्जयित्वा समासप्रत्ययविधौ प्रतिषेधः वक्तव्यः। तर्हि यथा तत्र
पचत् इति उगिदन्तं यत् प्रातिपदिकमस्ति तत्र उगितश्च इति ङीत् भवति तद्वत् पचन्तम् अतिक्रान्ता इति समस्तात् तदन्तात् अपि ङीत् विधिः तत्र अति पचन्तम् अतिक्रान्ता इत्यत्र अतिपचन्ति इति अपेक्षते तच्च न स्यात् कुतः समासविधौ प्रत्ययविधौ प्रतिषेधः उक्तः अत्र समासविधिरपि अस्ति प्रत्ययविधिरपि अस्ति तर्हि उभयमपि न स्यात् इत्युक्ते तद्भवति अत्र उगिद्वर्णम् उगिद् तत्र ग्रहणं कृतमस्ति हेतोः उगिद्ग्रहणं वर्जयित्वा समासविधि प्रत्ययविधिश्च वक्तव्यः तर्हि अत्र समासविधिरपि अस्ति प्रत्ययविधिरपि अस्ति अनन्तरं प्रत्ययविधिविषये एव पृथक्तया उदाहरणं स्वीकुर्मः यथा तत्र किमुक्तं प्रत्ययविधौ तदन्तग्रहणस्य प्रतिषेधः वक्तव्यः इत्युक्तौ अस्यापत्यम् इहि इत्यत्र अस्य तत्र अ इति मात्रमस्ति अकारमात्रं तर्हि ततः यथा इयप्रत्ययः सिद्ध्यति तद्वत् षष्ट्यन्तप्रकृतिकं यत् सुबन्तम् अदन्तं ततः न स्यात् अदन्तात् दक्ष इति प्रातिपदिकं तर्हि तत्र दक्ष इत्यस्मात् न स्यात् इति हेतोः तत्र प्रत्ययविधिः वर्तते इति हेतोः तत्र नाम प्रत्ययविधौ तत्र वर्णग्रहणमस्ति इति हेतोः नाम अकाररूपवर्ण इति तत्र गृहीत अत इय इति अकारमात्रं तत्र गृहीतमिति वर्णस्य ग्रहणमस्ति इति हेतोः वर्णग्रहणविषये तु तदन्तविधिः वक्तव्यः एव तत्र प्रतिषेधः न प्रवर्तते इति कृत्वा तत्र यथा तत्र अतय्य इति अस्यापत्यम् इहि इत्यत्र प्रवर्तते तद्वत् दक्षस्य अपत्यं दाक्षिः इत्यत्रापि प्रवर्तते इति तत्र उक्तम् एवम् उक्त्वा ततः परं विरामोऽवसानमिति अवसानसंज्ञा उक्ता नाम वर्णानां तत्र अभावः अवसानसंज्ञा स्यात् इत्युक्ते यदा वर्णानाम् उच्चारणाभावः अत्र उच्यते नाम विरमणं नाम विरामक्रिया तर्हि का क्रिया नाम उच्चारणाभावरूपा या क्रिया वर्तते तद् अवसानसंज्ञा इति अन्तिमे यदुच्चार्यते ततः परं वर्णान्तरस्य उच्चारणाभावः एव अवसानम् इत्युच्यते तर्हि अन्तिमवर्णः अवसानसंज्ञकः भवति एवम् अत एव तत्र रामात् इत्यत्र रामात् इति पञ्चमी एकवचने साध्यते किल तत्र अचः परस्य यरोद्वेवास्तः इत्यर्थकेन सूत्रेण अनचि च इति सूत्रेण अचि सति द्वित्वं न भवति तेन नाम अवसानेपि द्वित्वं सिद्ध्यति तर्हि रामात् इति द्वितकाररूपोऽपि तत्र द्वित्वकाररूपमपि तत्र सिद्ध्यति एवं तस्य फलम् अतः रामात् इत्यत्र यः तकारः अस्ति तस्य अवसानसंज्ञा नाम ततः परं किञ्चित् न उच्चार्यते तर्हि एकं वाक्यम् उच्चारितं तर्हि द्वितीयवाक्यं यदा पुनः आरभ्यते तत्र किम् इत्युक्ते वर्णानाम् उच्चारणे अपि अर्धमात्राकालिकव्यवधानम् अपेक्षते इति अग्रे सूत्रे उच्यते परसन्निकर्षसंहिता तर्हि अग्रिमवाक्यं यदा उच्चार्यते तत्र तन्मध्ये अव्यवहितोत्तरकाल वर्णोच्चारणाभावः इत्युच्यते तत्र किञ्चित् व्यवधानं स्वीकृत्य अस्माभिः द्वितीयं वाक्यम् आरभ्यते अतः पूर्ववाक्ये यः अन्तिमः वर्णः भवति तस्य तु अवसानसंज्ञा उच्यते एव अनन्तरं परसन्निकर्षसंहिता इति संहितासंज्ञा कथम् उच्यते वर्णानाम् अतिशयितः सन्निधिः संहितासंज्ञा स्यात् परस्परं तत्र सन्निकर्षः वर्णयोः भवति वर्णानां तत्र परस्परम् अतिशयितः सन्निधिः उच्यते चेत् सन्निहितत्वम् अविलम्बेन उच्चारणं परन्तु अविलम्बेन इत्युक्ते झटित्येव उच्चारयितुं न शक्यते अर्धमात्राकालिकव्यवधानेन वर्णान्तरस्य उच्चारणं भवति वर्णात् परं तर्हि तत्र संहिता इत्युच्यते इत्यस्ति तदुक्त्वा सुप्तिङ्गन्तं पदमिति अन्यदेकं सूत्रं पदसंज्ञाविधायकं तत्र सुप् च तिङ् च सुप्तिङ्गौ अन्ते यस्य तत् सुप्तिङ्गन्तम् इति तस्य पदसंज्ञा उच्यते नाम सुबन्तं तिङन्तं च पदसंज्ञं भवति सुप् इति अन्ते यस्य वर्तते तिङ् यस्य अन्ते भवति तत् पदसंज्ञकं भवति सुबन्तं तिङन्तं च यथा तत्र रामः इति सुबन्तस्य उदाहरणं पठति इति तिङन्तस्य उदाहरणम् इत्युक्तं तत्र मध्ये कश्चन प्रश्नः तिवारी महोदयानां गणेश तिवारी महोदयानाम् अन्तग्रहणं किमर्थं प्रत्ययग्रहणे तदन्ताग्राह्या इति वर्तते तर्हि अन्तग्रहणेन परिभाषा ज्ञाप्यते एतत् त्यक्त्वा अत्र अन्तग्रहणमस्ति किल एतत् त्यक्त्वा अन्यत्र तावत् यत्र तावत् प्रत्ययस्य संज्ञा क्रियते नाम संज्ञाविधौ प्रत्ययग्रहणे तद् नाम संज्ञाविधौ यत्र संज्ञाविधिः क्रियते तत्र प्रत्ययग्रहणे तदन्तस्य ग्रहणं न कर्तव्यम् इति परिभाषा अन्तग्रहणेन ज्ञाप्यते तत् उक्त्वा हलोऽनन्तरः संयोगः इति संयोगसंज्ञा उक्ता संयोगसंज्ञा नाम हलः अनन्तरः अन्तरशब्दः कीदृशः भवति विद्यमान अन्तरशब्दः अत्र व्यवधानपरकः
तर्हि व्यवधानपरः अयम् अन्तशब्दः भवति तस्य तर्हि व्यवधानञ्च विजातीयैरेव भवति इति हेतोः हलः इति अत्र उक्ता किल। तर्हि ये हल्वर्णाः सन्ति तत्र विजातीयेन नाम अज्वर्णैः यदा व्यवधानं न भवति मध्ये तदानीं संयोगसंज्ञा उच्यते। तर्हि किं तत्र यत्र बहवः हलः सन्निहिताः तत्रैव संयोगसंज्ञा भवति वा? तथा सति रक्त वर्ण इत्यादि स्थलेषु यत्र द्वयोः हलोः संयोगः वर्तते तत्र संयोगसंज्ञा न स्यात्। एवं नाम तत्र अचा व्यवधानं तत्र द्वयोः हलोः मध्ये नास्ति तत्र संयोगसंज्ञा न स्यात् इति हेतोः तत्र समासः उच्यते। हलौ च हलश्च हलः इति एकशेषः समासः कृतः इति। किञ्च इयं संज्ञा संयोगसंज्ञा इति महती संज्ञा वर्तते। टी भू भ इतिवत् लघ्वी संज्ञा नास्ति इति हेतोः महासंज्ञाकरणात् समुदायस्यैव इयं संज्ञा भवति न तु प्रत्येकम् इति। प्रत्येकं संज्ञा नास्ति इति हेतोः सुदृशत्प्रासाद इत्यत्र तकारस्य संयोगान्तलोपः न भवति इति। एकस्य वर्णस्य यदि संयोगसंज्ञा स्यात् तर्हि तत्र तकारस्य लोपः स्यात्। अनन्तरं तत्र अस्माभिः किञ्चित् उक्तं नाम किम् इत्युक्ते एकैकस्य न भवति समुदायस्यैव भवति तत्र किञ्चित् परिष्कृतरीत्या वक्तव्यं चेत् व्यासज्यवृत्तिधर्म अत्र भवति। व्यासज्यवृत्तिर्नाम का इत्युक्ते एकत्र अवृत्तित्वे सति उभयत्र वृत्तित्वं नाम एकत्र नाम एकस्मिन् वर्णे तस्य वृत्तिः नाम संयोगसंज्ञायाः वृत्तिः नास्ति। युक्तता कदा अस्य अनेन अस्य च अनेन इति युगपत् एकत्र अवृत्तित्वे सति उभयत्र वृत्तित्वं भवति तदानीमेव संयोगसंज्ञा उच्यते। तदेव व्यासज्यवृत्तिः इति कथ्यते। अनन्तरं रस्वं लघु रस्ववर्णः यः वर्तते तस्य लघुसंज्ञा संयोगे गुरु रक्तवर्ण इत्यादिषु पूर्ववर्णः यः वर्तते रस्वः यः उच्चारितः तस्य गुरुसंज्ञा भवति यदा परत्वेन संयोगः अस्ति चेत्। अनन्तरं दीर्घञ्च तस्यैव नाम दीर्घञ्च इत्युक्ते यः गुरुसंज्ञकः भवति दीर्घ नाम दीर्घसंज्ञकः भवति दीर्घञ्च गुरुसंज्ञा स्यात् इति तस्य गुरुसंज्ञा अपि उक्ता। दीर्घस्य गुरुसंज्ञा अपि उक्ता इति अनया रीत्या संज्ञाप्रकरणं सम्पन्नम् इति। सर्वेभ्यः धन्यवादाः। प्रायः विषयः अवगतः।